सर्वेभ्यो लहकृष्णं स्वागतयामि। अद्यतनपाठः अष्टमीकक्षात षोडशः पाठः वायुप्रदूषणस्य प्रश्नोत्तरम्। प्रथमतः एकपदेन उत्तरेत् वर्तमान औद्योगिकयुगे का समस्या प्रतिदिनं वर्धते एव उत्तर प्रदूषणस्य। श्वासमाध्यमेन कीदृशी वायु मानवशरीरे प्रविशति उत्तर दूषितः वायु। मानवजीवनं कथं सञ्जातम् उत्तर यन्त्रवत्। घ वायुमण्डलः केषां धूमेन दूषितः भवति उत्तर यानानां च। केषां विनाशं कृत्वा औद्योगिकक्षेत्राणां विकासः क्रियते उत्तर वृक्षाणां। पूर्णवाक्येन उत्तरे कः दूषितः सञ्जातः अद्यते उत्तर अद्यते सम्पूर्ण वायुमण्डल एव दूषितः सञ्जातः। केन प्रदूषणेन अनेको व्याधिभिः ग्रस्ताः सञ्जाता उत्तर वायु प्रदूषण जल प्रदूषण शब्द प्रदूषण च अनेकै व्याधिभिः ग्रस्ता सञ्जाता। कोई रोगै पीडिताः जनाः दृश्यते उत्तर कुत्रचित् हृदयरोगेन कुत्रचित् नेत्ररोगेन पीडिताः जनाः दृश्यन्ते। घ प्रदूषणेषु सर्वाधिक भयङ्करं किम् उत्तर वायुप्रदूषणः सर्वाधिक भयङ्करः अस्ति। न प्रदूषणसमस्यायाः सरलतमं समाधानं किं वर्तते उत्तर प्रदूषणस्य सरलतमं समाधानं वृक्षारोपणं। रिक्तस्थानानि पूरयेत् न स्वच्छ वायु अधिगम्यते न स्वच्छ जलं लभ्यते। प्रदूषणानि अपि विभिन्नानि भवन्ति वायुप्रदूषण जलप्रदूषण ध्वनिप्रदूषण च। वायुमण्डलस्य प्रमुखं कारणं विद्यते अद्यते औद्योगिकविकासः। यन्त्रालयानां यानानां च धूमेन वायुमण्डलः पूर्णरूपेण दूषितः भवति। वायुप्रदूषणस्य समाधानं वर्तमानं अस्माभिः सर्वैव। वायुप्रदूषणस्य विषये सप्तवाक्यानि लिखत। वायुप्रदूषणं सर्वाधिक भयङ्करम् अस्ति। वायुप्रदूषणस्य कारणात् हृदयरोगं भवति। वृक्षाणां विनाशं वायुप्रदूषणस्य प्रमुखं कारणं भवति। यन्त्रालयानां यानानां धूमेन वायुप्रदूषणः भवति। वृक्षारोपणम् अस्य समस्यायाः सरलतमं समाधानं सम्पूर्ण वायुमण्डलः दूषितः सञ्जातः अद्यते प्रदूषणस्य समाधानम् अस्माभिः सर्वैव कर्तव्यम्। परिचयो दीयतां क अनेन इदं शब्द तृतीया एकवचने माध्यमेन माध्यम शब्द तृतीया एकवचने पादपाः पादपः शब्द प्रथमा बहुवचने अस्माभिः अस्मत् शब्द तृतीया बहुवचने उद्योगानाम् उद्योग शब्द षष्ठी बहुवचने। नमो नमः। अद्यतनपाठः समाप्तः भवति। पुनः नूतनपाठेन सह